5G रेडियो तरङ्गाणां सम्पर्कात् कर्करोगस्य जोखिमः वर्धते इति उत्तमं प्रमाणं नास्ति। यद्यपि 5G प्रौद्योगिकयाः दीर्घकालीनप्रभावेषु शोधं प्रचलति, तथापि प्रतिष्ठितस्वास्थ्यसङ्घटनानां वर्तमान अध्ययनेन 5G कर्कटयोः मध्ये कोऽपि सम्बन्धः न दृश्यते। 5G 4G तथा प्राचीनमोबैल् जालस्य अपेक्षया उच्चावृत्ति रेडियोतरङ्गाणाम् उपयोगं करोति, परन्तु एताः तरङ्गाः अद्यापि अआयनीकरणविकिरणरूपेण वर्गीकृताः सन्ति। अस्य अर्थः अस्ति यत् तेषां कृते पर्याप्तशक्तिः नास्ति यत् ते DNA इत्यस्य क्षतिं कर्तुं शक्नुवन्ति, येन कर्करोगः भवितुम् अर्हति।